ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायस्य मध्ये वयं पठामः। अष्टादशाध्यायस्य अष्टादशाध्यायस्य चत्वारिंशत्तमश्लोकः अस्माभिः पठितः। चत्वारिंशत्तमश्लोके कश्चन मुख्यः विषयः तत्र उक्तः श्रीकृष्णेन। कः विषयः इत्युक्ते पृथिव्यां वा दिवि देवेषु वा पुनः न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः यत् सत्त्वं प्रपञ्चे किमपि वस्तु नास्ति यस्मिन् त्रयः गुणाः न सन्ति इति। त्रयः गुणाः न सन्ति, त्रयाणां गुणानां समाहारः एव इदं जगत्। एवं सर्वत्र जगति वयं सर्वेपि जगति एव वयं सर्वेपि स्मः। अतः अस्मासु सर्वेष्वपि न केवलं मनुष्येषु अपि तु जन्तुषु सर्वेषु जन्तुषु सर्वेषु प्राणिषु सर्वेषु वस्तुषु सेण्टियेण्ट् इन्सेण्टियेण्ट् इति वदामः स्थावरजङ्गमात्मकेषु वस्तुषु ब्रह्मादिस्तम्भपर्यन्तेषु इति वदामः खलु। एवं सर्वेषु भूतेषु सर्वेषु वस्तुषु अपि त्रयः गुणाः वर्तन्ते एव इति। न तदस्ति पृथिव्यां दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं। प्रकृतिजैर्युक्ते प्रकृतिजैः इत्युक्ते प्रकृतितः जातैः गुणैः मुक्तम्। अर्थात् गुणैः मुक्तं, गुणैः विरहितम् इति। मुक्तम् इत्युक्ते गुणैः विरहितं वस्तु प्रपञ्चे कुत्रापि नास्ति। सर्वत्र सर्वेषु जन्तुषु सर्वेषु भूतेषु वर्तते एव इति अत्र उक्तम्। अर्थात् किं चतुर्दशाध्यायादारभ्य गुणानां प्रामुख्यम् अत्र वर्णितमस्ति। गुणाः कथं तत्र गुणानां प्राधान्यं, सत्त्वगुणवान् कथं वर्तते, तमोगुणवान् कथं वर्तते, रजोगुणवान् कथं वर्तते, तस्य सत्त्वगुणस्य सात्विकं ज्ञानं कथं वर्तते, राजसं ज्ञानं कथं वर्तते, तामसं ज्ञानं कथं वर्तते इत्येवं ज्ञानं कर्म च कर्ता च त्रयः तत्रापि त्रिविधं तत्र उक्तम्। एवमेव धृतिः बुद्धेर्भेदं धृतेश्चैव इति। बुद्धिः सात्विकी बुद्धिः कीदृशी, सात्विकी राजसी बुद्धिः कीदृशी इति। एवमेव धृतिमधिकृत्य एवं गुणानां प्रभावः मनुष्येषु एव। कुतः इत्युक्ते वयम् इदानीं जन्तूनां विषये चर्चां न कुर्मः। मनुष्याणां विषये मनुष्याधिकारत्वात् शास्त्रस्य इति एकं वाक्यं वर्तते। शास्त्रे मनुष्याः एव अधिकारिणः, मनुष्याधिकारत्वात् शास्त्रस्य इति। अत एव मनुष्याणामेव अत्र प्रसक्तिः। अतः मनुष्येषु वयं किं पश्यामः समाजे। समाजे इदानीं किञ्चिदिव सङ्करमिव दृश्यते, साङ्कर्यं जातं। परन्तु पूर्वस्मिन् काले ब्राह्मणः क्षत्रियः वैश्यः शूद्रः इति वर्णानां विभागः आसीत् खलु। तेषां स्थितिः कीदृशी इति इदानीं ज्ञातव्यमस्ति। ब्राह्मणाः तेषां ब्राह्मणः इति कश्चन वर्णः, क्षत्रियः इति कश्चन वर्णः, एवमेव वैश्यः इति शूद्रः इति वर्णाः चत्वारः वर्णाः सन्ति खलु। तेषां कथं विभागः जातः, कथं विभागं कर्तुं शक्नुमः, एवम् अत्र इदानीं द्रष्टव्यमस्ति। एवमेव तेषां कर्माणि कथं भवन्ति इति अस्माभिः चतुर्थाध्याये अपि दृष्टमस्ति। चतुर्थाध्याये त्रयोदश श्लोकः इति मन्ये। त्रयोदशश्लोके चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् इति श्रीकृष्णेन उक्तमासीत् खलु। चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः इति उक्तवान् श्रीकृष्णः। अत्र चातुर्वर्ण्यं चतुर्णां वर्णानां समाहारः चातुर्वर्ण्यम् इति खलु अर्थः। चतुर्णां वर्णानां समाहारः एव इदं जगत् सर्वमपि। सर्वत्र न केवलं भारतदेशे अपि तु सर्वेषु देशेषु अपि ब्राह्मणगुणाः मनुष्येषु सन्ति। एवमेव क्षत्रियगुणाः सन्ति। एवमेव वैश्यगुणाः वा शूद्रगुणाः वा मनुष्येषु सर्वत्र सन्ति।
तत् द्रष्टव्यमेव, द्रष्टुं शक्यते एव। परन्तु अस्माकं समाजे वयं पश्यामः इमं विभागं, परन्तु प्रपञ्चे सर्वत्रापि अमेरिकादेशे वा आस्ट्रेलियादेशे वा ब्राह्मणाः सन्ति। ब्राह्मणाः इत्युक्ते ब्राह्मणगुणाः तत्रापि सन्ति, एवमेव शूद्रगुणाः तत्रापि सन्ति। एवम् अत्र मनुष्याणां विभागः कथं, गुणानाम् अनुसारेण, गुणानाम् अपेक्षया मनुष्याणां विभागः अपि कुतः? मनुष्याणां विभागः इत्युक्ते परिशीलनं। तत्र विभक्तुं तत्र उद्देशः नास्ति, विभक्तुम् उद्देशः नास्ति। यदस्ति जगति, यदस्ति तस्य विश्लेषणमेव। अविभक्तं विभक्तेषु इति अस्माकं बुद्धिः, तत्र सर्वत्र एकत्वदर्शनमेव अस्माकं बुद्धिः। अत्र विभक्तं विभजनं कस्मात् इति न प्रष्टव्यं। विभजनं न क्रियते, परन्तु वस्तुस्थितिः वर्ण्यते। अत्र वस्तुस्थितिः, एवं स्थितिः वर्तते, एवं एवं केषाञ्चित् मनुष्याणां अयं मनुष्येषु, केषुचित् मनुष्येषु अयं गुणः वर्तते, अन्येषु अन्यः गुणः वर्तते इति वस्तुस्थितिः या वर्तते तस्यैव वर्णनम् अत्र दृश्यते। इदानीम् अस्माभिः एकचत्वारिंशत्तमः श्लोकः पठनीयः। श्रीनिवासः कृपया पठतु। तथैव आचार्य। ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। व्याख्याः पठनीयाः। मुख्याः व्याख्याः सन्ति। अत्र शङ्कराचार्याणां भाष्यमपि वर्तते। प्रथमं श्लोकं पश्यामः। ब्राह्मणक्षत्रियविशाम् एक एव समासः। ब्राह्मणक्षत्रियविशः इति तत्र द्वन्द्व, बहुपदद्वन्द्व। ब्राह्मणाः क्षत्रियाः विशश्च। विशः इति शब्दः विट् शब्दस्य बहुवचनं। विट् विट् विशौ विशः इति, विट् विशौ विशः इति। विट् इत्युक्ते सिटिजन् इति यत् वदामः आङ्ग्लभाषायां, विट् इति शब्दस्य स एव अर्थः आसीत्। विट् इत्युक्ते सिटिजन्, सर्वे सर्वे जनाः विशः इति। एवं ब्राह्मणाः क्षत्रियाः विशः इति ब्राह्मणक्षत्रियविशः। तेषां ब्राह्मणक्षत्रियविशाम् षष्ठी बहुवचनमेव, तेषाम्। एवमेव शूद्राणां च। हे परन्तप, परन्तप इत्युक्ते हे शत्रूणां ताप, हे शत्रूणां तापक अथवा शत्रूणां तापन। अर्थात् शत्रून् तापयति इति, शत्रून् तापयति इति शत्रुतापनः अथवा परं तपः, परान् तापयति इति परन्तप। तेषां कर्माणि प्रविभक्तानि इति एक एव शब्दः। स्वभावप्रभवैः समासः। स्वभावः प्रभवः येषां, ते स्वभावप्रभवाः इति। स्वभावप्रभवाः गुणाः इति। स्वभावः इत्युक्ते अस्माकम् आङ्ग्लभाषायां वयम् अस्माकं नेचर् इति वदामः। तेषां हिस् नेचर् इस् लैक् दट् इति वदामः। स्वभावः, स्वभाव स्वभावः एव प्रभवः। प्रभवः इत्युक्ते कारणं। स्वभावः एव तेषाम् उत्पत्तेः कारणमिति। अस्माकं स्वभावः एव अस्माकं गुणानाम् उत्पत्तेः कारणमिति। उदाहरणतया मम स्वभावः सत्त्वगुणस्वभावः इति, सत्त्वगुणः मम स्वभावः इति चिन्तयतु। तस्मात् मम अन्ये गुणाः इत्युक्ते मम कर्माणि एवं भवन्ति। मम मयि यदि यदि मयि सत्त्वगुणस्य आधिक्यं वर्तते, तत्र किं भवति? तत्र किञ्चित् शमः, दमः, तितिक्षा इत्यादयः स्वभावतः दृश्यन्ते, स्वभावशः प्रकटीभवन्ति। मम व्यवहारे, लोकव्यवहारे, मम मम वर्तने वा मम लोकव्यवहारे सर्वत्र शमः, दमः, तितिक्षा इत्यादि गुणाः दृश्यन्ते। यदि एव एतादृशाः गुणाः न दृश्यन्ते, अन्ये अन्ये गुणाः दृश्यन्ते इति चिन्तयतु। शौर्यं वा, तेजः वा, धृतिः वा, दाक्ष्यं वा, गर्धः इत्युक्ते ग्रीड् इति वदामः, गर्धः वा, लोभः वा, मोहः वा इत्यादि गुणाः दृश्यन्ते चेत् तेषाम् अनुसारेण सत्त्वरजस्तमोगुणानां वर्णनं कृतमासीत् खलु। सत्त्वगुणस्तमोगुणानां वर्णनं पूर्वं विस्तरेण, अतिविस्तरेण कृतमासीत्। अत्र यदि मयि मोहः वर्तते, अर्थात् मयि तामसगुणः वर्तते इति, अथवा मयि लोभः वर्तते, मयि वैश्यगुणाः सन्ति इति, वैश्य वैश्य किं गुणः वर्तते, वैश्यगुणः इति न, रजोगुणः वर्तते इति, इत्येवं
अस्माकं कर्माणाम् अस्माकं गुणाः ये गुणाः प्रकटीभवन्ति तेषाम् अपेक्षया ओ अयम् अत्र ब्राह्मणवर्णः अयं शूद्रवर्णः अयं क्षत्रियवर्णः इति ज्ञातव्यः खलु तदेव अत्र वर्णयति स्वभावप्रभवैः स्वभावः प्रभवः इत्युक्ते कारणं प्रभावः स्वभावः प्रभवः येषां अर्थात् स्वभावः कारणं येषां ते स्वभावप्रभवाः तैः गुणैः इति तैः गुणैः इत्युक्ते सत्त्वादिगुणैः इति सत्त्व रजस्तमोगुणैः इति स्वभावप्रभवैर्गुणैः सत्त्वगुणस्य प्रभावः सत्त्वगुणस्य प्रकटनं दृश्यते एव एवमेव रजोगुणस्य प्रकटनं रजोगुणकार्याणि करोति सः एवमेव तमोगुणकार्याणि अन्यः करोति तानि कार्याणि दृष्ट्वापि वयं ओ अयं सत्त्वगुणवान् अयं रजोगुणवान् इति वयं वक्तुं शक्नुमः इदानीं श्लोकं पश्यामः ब्राह्मणक्षत्रियविषां शूद्राणाञ्च ब्राह्मणक्षत्रियविषः इति त्रयः वर्णाः एकत्र एकस्मिन् समासे स्वीकृताः त्रयः वर्णाः ब्राह्मणाः क्षत्रियाः वैश्याः इति त्रयः वर्णाः सन्ति खलु तेषाम् एकत्र समासकरणं परन्तु शूद्राणां असमासकरणम् इत्युक्ते समासे न स्वीकृताः ते कस्मात् कारणात् इत्युक्ते एते ब्राह्मणक्षत्रियविषः इति द्विजातयः इति द्विजातयः द्विजाति इत्युक्ते अर्थः कः द्विवारं जातः प्रथमं मातृगर्भात् प्रथमं यत् जन्म प्राप्यते तत् प्रथमं जन्म प्रथमा जातिः अथवा द्वितीयं जन्म कदा इत्युक्ते यदा उपनयनं भवति उपनयनसमये अथवा मौञ्जीधारणसमये इति वदामः खलु मौञ्जीधारणसमये पिता कः माता का इत्युक्ते माता च सावित्री पिता गुरुः इति अत्र तत्र मधुसूदन सरस्वत्याः व्याख्यायां तत्र किं वर्तते मातुः अग्रे अधिजननं द्वितीयं मौञ्जीबन्धने इति मातुः अग्रे अधिजननं तत्र केषां गौतमस्मृत्यां वा कुत्रचित् ते श्लोकाः अत्र लिखिताः मातुः अग्रे अधिजननं द्वितीयं मौञ्जीबन्धने अनन्तरं च अत्रास्य माता सावित्री पिता त्वाचार्य उच्यते माता सावित्री पिता तु आचार्य उच्यते आचार्यः इत्युक्ते यः गायत्रीं तत्र बोधयति प्रायः पिता एव अङ्के स्थापयित्वा दक्षिणाङ्के स्थापयित्वा पुत्रं दक्षिणाङ्के स्थापयित्वा तत्र किमपि यवनिकां तत्र स्थापयित्वा किं तत्र रहस्येन अतिरहस्येन तस्य कर्णे किं गायत्रीं जपति कर्णे गायत्रीं जपति गायत्रीं बोधयति इति आचार्यः कुत्रचित् आचार्यः अपि भवति कुत्रचित् अन्ये आचार्याः यः कश्चित् आचार्यः तत्र कुलगुरुः वर्तते चेत् सः आचार्यः आगत्य तत्र किं उपदेशं करोति गायत्र्याः उपदेशं करोति इति माता च सावित्री पिता त्वाचार्य उच्यते इति अत्र विषयः अत एव ते द्विजातयः इति तत् द्वितीयं जन्म इति यथा अन्यमतेषु अपि ते अपि किं कुर्वन्ति किमपि बैप्टिजम् इत्यादिकं कुर्वन्ति खलु तत्र द्विजाति इति न वदन्ति ते केवलं कन्वर्षन् इति परन्तु अत्र कन्वर्षन् नास्ति परन्तु एकस्यां दशाम् अतीत्य अन्यां दशां ते प्राप्नुवन्ति इति अन्यां दशाम् इत्युक्ते एतावत्पर्यन्तं वेदाध्ययनस्य अधिकारः नासीत् इदानीं वेदाध्ययनस्य अधिकारः वर्तते इति तत्र गुरुकुले गत्वा तत्र वेदान् अधीते इति एवं उपनयनसमये द्वितीयं जन्म इति ज्ञातव्यम् अत एव द्विजाः इति वदामः द्विजाः परन्तु ये शूद्राः इत्युक्ते एकजातिः इति ते उच्यन्ते द्विजातिम् एकजातिः इत्युक्ते एकमेव जन्म द्वितीयं जन्म नासीत् तेषाम् उपनयनं न कृतम् इति कारणात् अनुपनीताः इति कारणात् शूद्राणाञ्च परन्तप कर्माणि प्रविभक्तानि प्रकर्षेण इत्युक्ते सम्यक् विभक्तानि सम्यक् व्यवस्थितानि इत्युक्ते एवं व्यवस्था अस्ति व्यवस्था कृता अत एव व्यवस्थितानि कर्माणि व्यवस्थितानि स्वभावप्रभवैः गुणैः
अत्र स्वभावः इति शब्दस्य शङ्कराचार्याणां भाष्यं पश्यामः चेत् त्रयः अर्थाः तत्र दत्ताः। अर्थात् त्रिविधं तत् वाक्यं व्याख्यातमस्ति। शङ्कराचार्याणां भाष्यं कुत्र तत्र अस्ति। एवं कर्माणि प्रभवः येषां तैः समाधीन् अथवा ब्राह्मणस्वभावस्य स्वभावः स्वभाव इति शब्दस्य तत्र प्रकृतिः इति वदामः खलु। स्वभावः इत्युक्ते ईश्वरस्य प्रकृतिः माया इति वदामः। ईश्वरस्य प्रकृतिः ईश्वरस्य प्रकृतिः अथवा माया इति शब्दं वयं जानीमः। अत्र स्वभावशब्दस्य प्रकृतिः त्रिगुणात्मिका माया सा प्रभवः येषां गुणानां ते स्वभावप्रभवाः इति। सा एव गुणानां सा एव प्रभवः। प्रभवः इत्युक्ते कारणं येषां गुणानां ते स्वभावप्रभवाः इति। अर्थात् मायायाः जाताः प्रकृतेः जाताः इति। प्रकृतेः जाताः गुणाः इत्युक्ते सत्त्वादिगुणाः एव। साक्षात् सत्त्वादिगुणाः एव तत्र स्वभावप्रभवैः इत्युक्ते सत्त्वादिगुणैः सत्त्वादिगुणानां कारणात् ये अत्र अन्यः अस्माकं कर्माणि यानि प्रकटीभवन्ति तानि कारणानि अत्र उक्तानि इति। माया येषां गुणानां ते स्वभावप्रभवाः शमादीनि कर्माणि प्रविभक्तानि ब्राह्मणादीनां गुणानाम् अनुसारेण शमादीनि कर्माणि प्रविभक्तानि इति। अयं अस्मिन् बालके शमो किं सत्त्वगुणः वर्तते। अतः पूर्वस्मिन् काले बालकानां परीक्षा अपि आसीत् इति गम्यते। कथमित्युक्ते मनुस्मृतौ एकः श्लोकः वर्तते द्वितीयाध्याये 148 इत्युक्ते अष्टचत्वारिंशदुत्तर एकशत शततम श्लोके अष्टचत्वारिंशदुत्तरशततमश्लोके 148 श्लोके श्लोकः एवमस्ति। आचार्यस्त्वस्य यां जातिं विधिवत् वेदपारगः आचार्यस्त्वस्य यां जातिं विधिवत् वेदपारगः उत्पादयति सावित्र्या सावित्र्या यां जातिम् उत्पादयति सा सत्या सा अजरामरा इति। अर्थात् समाजस्य आरम्भकाले प्रायः एतावत् किं पापुलेशन् न आसीत्। ग्रामीण वातावरणमासीत् इति चिन्तयन्तु ग्रामीणस्थितिः अथवा कुत्रचित् कश्चित् आचार्यः बालकस्य परीक्षां करोति। अस्मिन् क्षत्रियगुणाः सन्ति अथवा रजोगुणाः सन्ति अत्र एवम् अयं क्षत्रियः भवतु अयं बालकः वैश्यः भवतु अयं शूद्रः भवतु इत्येवं प्रायः केवलम् एवं गम्यते। एवम् आसीत् इति न वक्तुं शक्नुमः। कृपया श्लोकं पठन्तु 2-148 मनुस्मृतिं तत्र एवं गम्यते। एवं स्वभावप्रभवैः गुणैः कर्माणि प्रविभक्तानि इति यत्र शङ्कराचार्याणां भाष्ये यदुक्तं तदनुसारेण एव सः श्लोकः अस्ति। अर्थात् तत्र पुनः पश्यन्तु ईश्वरस्य प्रकृतिः त्रिगुणात्मिका माया सा प्रभवः इत्युक्ते कारणं येषां गुणानां ते स्वभावप्रभवाः तैः शमादीनि कर्माणि प्रविभक्तानि प्रभवानां स्वभावप्रभवाः ये गुणाः सन्ति तेषामनुसारेण इति। एतेषामनुसारेण एव कर्माणि प्रविभक्तानि इति प्रथमः अर्थः। अनन्तरं च अथवा इति ब्राह्मणस्वभावस्य सत्त्वगुणः प्रभवः कारणं। ब्राह्मणस्वभावं पश्यामः। ब्राह्मणस्वभावम् इत्युक्ते तस्य वर्तनं समाजे तस्य वर्तनं एवमस्ति इति। तस्य कारणं किम् इत्युक्ते सत्त्वगुणः कारणम् इति एव। ब्राह्मणस्वभावस्य सत्त्वगुणं कारणम्। एवमेव क्षत्रियस्वभावस्य किं कारणम् इत्युक्ते रजोगुणः कारणं। रजोगुणं प्रथमस्थाने वर्तते रजोगुणः प्रथमस्थाने वर्तते सत्त्वगुणः द्वितीयस्थाने वर्तते। उपसर्जनमिति वदामः। अप्रधानता सत्त्वगुणस्य प्रधानता रजोगुणस्य गौणत्वम् इत्युक्ते सेकेण्डरी इति सत्त्वगुणस्य गौणता। एवमेव वैश्ये किं भवति वैश्ये रजोगुणस्य प्राधान्यं वर्तते। तमोगुणस्य गौणत्वं वर्तते। सत्त्वगुणस्य गौणत्वं न वर्तते तमोगुणस्य गौणत्वं वर्तते। एवमेव शूद्रस्य तमोगुणस्य आधिक्यं वर्तते। तमोगुणस्य आधिक्यं यत्र वर्तते तत्र शूद्रः इति। एवं
किम् अथवा तेषां वाक्यं ब्राह्मणस्वभावस्य सत्त्वगुणः प्रभवः कारणम् तथा क्षत्रियस्वभावस्य सत्त्वोपसर्जनं रजः कारणम् इति गुणानाम् अनुसारेण ब्राह्मणस्वभावस्य अनुसारेण तत्र गुणः एवं वर्तते इति अत्र चिन्तनीयम् इति एवं द्वितीयः अर्थः तृतीयः अर्थः अपि किं स्वभावः इत्युक्ते अथवा जन्मान्तरकृतः संस्कारः प्राणिनां वर्तमानजन्मनि अभिव्यक्तः स्वभावः इति जन्मान्तरकृतः जन्मान्तरकृतः संस्कारः संस्कारः नाम कः वयं यानि यानि कर्माणि कुर्मः लोके बहिः गत्वा केनचित् सह सल्लापः भवति किञ्चित् कालं तेन सह सम्पर्कः भवति इति चिन्तयन्तु सः सम्पर्कः वा तत् इंटराक्शन् इति आङ्ग्लभाषायां वदामः तस्य किम् इम्प्रेशन् इति वदामः मम मनसि वर्तते मम मनसि तत् इम्प्रेशन् वर्तते स एव संस्कारः इति मम मनसि वर्तते ओ अयम् उत्तमगुणः इति कश्चन भावः मम मनसि भवति तत् सबकान्शियस् मध्ये एव संस्काररूपेण संस्काररूपेण मम मनसि एव अन्तःकरणे भवति तदेव चित्तमिति वदामः खलु एवं तत्र वसति एवम् अनेके संस्काराः सन्ति अनुदिनम् अनेकानि कर्माणि कुर्मः तेषां कर्मणां संस्काराः अस्मासु भवन्ति एव तेषाम् अनुसारेण एव वयम् अग्रिमकार्याणि कुर्मः उदाहरणतया कश्चन मम मित्रम् इति मम कश्चन मम मित्रमिति चिन्तयन्तु तं मिलित्वा अहं पुनः आनन्दम् अनुभवामि अर्थात् मम मनसि संस्काराः वर्तन्ते मम चित्ते संस्काराः वर्तन्ते तेषां संस्काराणाम् अनुसारेण अहं तस्य हैण्ड्शेक् इत्यादिकं करचालनं करोमि सुमुखतया तत्र भाषणं करोमि एवं मम वर्तनं भवति तदेव कण्डीषन्ड् रेस्पान्स् इति आङ्ग्लभाषायाम् इदानीं सैकालजिस्ट् वदन्ति खलु वासनाः संस्काराः इति वदामः तेषाम् अनुसारेण एव अस्माकं प्रवर्तनं भवति इति कण्डीषन्ड् रेस्पान्स् इति एवम् अस्माकं संस्काराः भवन्ति खलु संस्काराः कुत्र वर्तन्ते पूर्वस्मिन् जन्मनि ये संस्काराः सन्ति ते संस्काराः मम अन्तःकरणे आसन् मम अन्तःकरणे ते संस्काराः सर्वे अपि आसन् ताः वासनाः संस्कारः इति पुंलिङ्गशब्दः इति मन्ये वासना इति स्त्रीलिङ्गशब्दः ताः वासनाः मम अन्तःकरणे आसन् अनन्तरं च अस्मिन् शरीरे लिङ्गशरीरे इदं शरीरं यदा स्वीकृतमासीत् ताः वासनाः अत्रापि सन्ति पूर्वकृतसंस्काराः अस्मिन् जन्मनि अभिव्यक्ताः भवन्ति खलु तदेव तत्र तृतीयः अर्थरूपेण शङ्कराचार्यैः दत्तमस्ति स्वभावः प्राणिनां वर्तमानजन्म अथवा जन्मान्तरकृतसंस्कारः प्राणिनां वर्तमानजन्मनि अभिव्यक्तः स्वभावः वर्तमानजन्मनि कस्मात् कारणात् अभिव्यक्ताः इत्युक्ते स्वकार्याभिमुखत्वेन इति ते वदन्ति स्वकार्यं करणीयं वासनानाम् अनुसारेण वयं कर्माणि कुर्मः इत्येवं त्रयः अर्थाः दत्ताः त्रीन् अपि वयं स्वीकर्तुं शक्नुमः तत्र न कश्चित् बाधः वर्तते पूर्वजन्मकृतानां कर्मणां संस्काराः इदानीं फलोन्मुखाः भवन्ति एवं संस्कारात् जाताः गुणाः इत्यपि वयं वक्तुं शक्नुमः इति ते वदन्ति अत्र नीलकण्ठव्याख्या अपि द्रष्टव्या नीलकण्ठव्याख्यायां ते वदन्ति नीलकण्ठाचार्याः मधुसूदनसरस्वती आचार्याः ते अपि शङ्कराचार्याणां भाष्यमेव स्वीकुर्वन्ति शङ्कराचार्याणां भाष्ये ये त्रयः अर्थाः तत्र दत्ताः तेषां स्वीकारः तत्रापि दृश्यते परन्तु नीलकण्ठव्याख्यायाम् एकः अन्यः विषयः अपि तत्र लिखितमस्ति एवं अत्र ते किं वदन्ति अस्माकं गुणानां स्वभावप्रभवैर्गुणैः इति वदामः खलु अर्थात् स्वभावः प्रभवः येषाम् इति स्वभावः इत्युक्ते अस्माकं तृतीयम् अर्थं स्वीकृत्य पूर्वजन्मकृतानां कर्मणां संस्काराः फलोन्मुखाः इति वर्तते खलु तम् अर्थं स्वीकृत्य किं तत्र पश्यन्तु कश्चन ब्राह्मणवर्णे जातः
इति वदामः चेत् ब्राह्मणगुणाः सन्ति इति न वक्तुं शक्यते। अत्र विषयः कश्चन ब्राह्मणवर्णे जातः, ब्राह्मण पिता अस्ति, ब्राह्मण माता अस्ति, तत्र तयोः पुत्ररूपेण जातः। परन्तु तस्मिन् ब्राह्मण वर्णस्य ये गुणाः, वर्णविषये ये गुणाः वर्णिताः, ते गुणाः तस्मिन् न सन्ति, स्वभावः नास्ति इति तत्र विषयः। इदानीं पश्यामः, यथा हि द्रोणादिषु ब्राह्मणेष्वपि शौर्याधिक्यं, ब्राह्मणेषु यद्यपि द्रोणः ब्राह्मणः, तस्मिन् शौर्य इति गुणः वर्तते। शौर्यं कुत्र अस्ति? क्षत्रिये वर्तते। यद्यपि ब्राह्मण जातिः, परन्तु गुणाः गुणरूपेण गुण गुणानाम् अपेक्षया सः क्षत्रियः इति। ब्राह्मणेष्वपि शौर्यादिकं, भरतादिषु क्षत्रियेष्वपि शमादिकं दृष्टं। भरत इत्युक्ते कः भरतः? जडभरतः इति। भरतः इति कश्चन राजा वर्तते खलु। महाभारते अपि कथा वर्तते। श्रीमद्भागवते भरतस्य कथा विस्तरेण वर्तते। एवं भरतः तत्र ब्राह्मणगुणाः सन्ति तस्मिन्। यद्यपि सः क्षत्रियः, तथापि तस्मिन् ब्राह्मणगुणाः सन्ति इति। एवं भरतादिषु क्षत्रियेष्वपि शमादिकं दुष्टम् एवम् इतरत्र। ते लिखन्ति, के नीलकण्ठचतुर्धरः, तस्मात् यस्मिन् कस्मिंश्चित् वर्णे शमादयः दृश्यन्ते, यत्र यत्र शमादयः, यस्मिंश्चित् वर्णे शमादयः दृश्यन्ते, सः शूद्रोऽपि एतैर्लक्षणैः ब्राह्मण एव ज्ञातव्यः। शूद्रोऽपि इत्युक्ते शूद्रवर्णे जातः अपि, शूद्रवर्णे जातः अपि अथवा शूद्रकुले जातः अपि, शूद्रवर्णे जातः अपि एतैः लक्षणैः ब्राह्मण एव ज्ञातव्यः। यत्र च ब्राह्मणेऽपि शूद्रधर्माः दृश्यन्ते, कश्चित् ब्राह्मणवर्णे जातः परन्तु तस्मिन् शूद्रधर्मः सर्वदा लेज़ी वर्तते, सर्वदा लेथार्जिक् वर्तते, अध्ययने वा किमपि तत्र आसक्तिः नास्ति, ज्ञाने आसक्तिः नास्ति इत्येवम्। शमादिषु ब्राह्मणेषु, ओके, यस्मिन् कस्मिंश्चित् वर्णे, ओके, यत्र च ब्राह्मणेऽपि शूद्रधर्माः दृश्यन्ते सः सः शूद्र एव। तथा च आरण्यके, आरण्यके इत्युक्ते अरण्यकाण्डे, अर्थात् वन अरण्य पर्व, नाट् काण्ड, काण्ड इति रामायणस्य शब्दः खलु। अरण्यके इत्युक्ते अरण्यपर्व, अरण्यपर्व इत्युक्ते वनपर्वः इति वदामः, वनपर्व इति वदामः। वनपर्वे सर्पभूतं नहुषं प्रति, तत्र नहुष उपाख्यानः वर्तते खलु, नहुषोपाख्यानं वर्तते खलु। तत्र किं नहुषोपाख्यानं वयं सर्वे जानीमः। नहुषः भीमं गृह्णाति, भीमं वेष्टयित्वा त्वं मम आहारः, अहं त्वां खादिष्यामि इति वदति। तदानीं भीमः, यद्यपि भीमः अतीव बलवान्, तथापि भीमः तत्र नहुषस्य समीपे आसक्तः एव आसीत्। तस्मिन् समये धर्मराजः तत्र गच्छति। तदानीं धर्मराजः पृच्छति, को भवान् इति पृच्छति चेत्, एवम् अहम् एवमस्मि, मम प्रश्नानां समाधानं सम्यक् ददाति चेत् अहम् एवं मोचयिष्यामि, एनं मोचयिष्यामि इति सः वदति। अनन्तरं च कः प्रश्नः इत्युक्ते, प्रश्नाः केचन सन्ति प्रश्नाः, तत्र मुख्यः प्रश्नः ब्राह्मणः कः इति अत्र विषयः। अत्र अस्मिन् सन्दर्भे कश्चन किमपि सम्भाषणं वर्तते तयोर्मध्ये। अत्र तस्मिन् सन्दर्भे इदं वाक्यं वर्तते, यस्मिन् कस्मिंश्चित् वर्णे, ओके, स ब्राह्मण इति श्रुतः, तत्र कुत्र अस्ति, सर्पभूतं नहुषं प्रति युधिष्ठिरवाक्यं, युधिष्ठिरः एवं वदति नहुषं प्रति इति। सत्यं दानं क्षमा शीलम् आरुषंस्यं तपो घृणाम् दृश्यन्ते यत्र नागेन्द्र स ब्राह्मण इति श्रुतः इति। एते गुणाः, यत्र यत्र एते गुणाः दृश्यन्ते, सत्यं, दानं, क्षमा, शीलम्, आनुशंस्यम्, आनुशंस्यम् इत्युक्ते अहिंसा इति, अहिंसकः इति। आनुशंस्यं, नृशंसस्य भावः नृशंस्यम्, आनुशंस्यम्, न नृशंसः इति। तपः, घृण, कम्पेशन्, दृश्यन्ते यत्र नागेन्द्र स ब्राह्मण इति स्मृतः। एवमेव यत्र एतत् लक्ष्यते सर्प वृत्तं स ब्राह्मण इति स्मृतः, यत्र एतत् न भवेत् सर्प तं शूद्रमिति निर्दिशेत्
यत्र एते गुणाः न वर्तन्ते तं शूद्रमिति निर्दिशेत् इति। अतः यदि तस्मिन् रजोगुणाः सन्ति चेत् क्षत्रियः इति निर्दिशेत्, एवं वैश्यगुणाः सन्ति चेत् वैद्यः इति निर्दिशेत्, अथवा शूद्रगुणाः सन्ति चेत् शूद्रः इत्येव निर्दिशेत् इति तत्र महाभारते महाभारते व्यासमहर्षिणा एव उक्तमस्ति। व्यासमहर्षेः एकम् अन्यत् वाक्यमपि वर्तते। किं जातिः इति निर्णेतुम्, इदानीं जातिः निर्णेतुं न शक्यते। कस्मात् इति कारणात्, वर्णसङ्करकारणात् जातिरत्र महासर्प इति कश्चन सोऽपि श्लोकः वर्तते एव। जातिरत्र महासर्प निर्णेतुं न शक्यते इति कश्चन श्लोकः वर्तते। कस्मात् कारणात् इत्युक्ते महान् सङ्करः जातः, वर्णानां सङ्करः जातः इति कारणात् अयं ब्राह्मणः अयं क्षत्रियः इति न ज्ञातुं शक्यते। अत एव गुणानाम् अनुसारेण, तस्य गुणानाम् अनुसारेण अयं ब्राह्मणः इति वक्तव्यमिति व्यासमहर्षेः वाक्यम् एवं वर्तते। तत्र अन्यः मुख्यः विषयः अपि अस्माभिः ज्ञातव्यमस्ति। किम् इत्युक्ते, इदानीन्तनकाले वयं किं वदामः, कुलम् इति वदामः। वर्णाः चत्वारः एव, गुणानाम् अनुसारेण गुणानाम् अपेक्षया चत्वारः एव वर्णाः। यदि सत्त्वगुणस्य आधिक्यं वर्तते ब्राह्मणः इत्येवं पुनः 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 न अपेक्षा वर्तते वचनस्य। चत्वारः एव वर्णाः गुणानाम् अपेक्षया। परन्तु प्रायः चतुस्सहस्रपर्यन्तम् अस्माकं समाजे कुलानि सन्ति इति कुलानां गणना कृता। कुलानां गणनं राजकीयजनानां कृते अत्यन्तं प्रीतिकरः विषयः। कस्मात् कारणात् इत्युक्ते, समाजम् अस्माकं समाजं विभज्य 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 तान् सर्वान् अपि भवद्भ्यः एवं दास्यामि। भवद्भ्यः इत्युक्ते उदाहरणतया किमपि लिङ्गायतकुलः कुलमिति वा, कश्चन अन्यत् किमपि अन्यत् कुलं वा, रेड्डिकुलं वा, अन्यत् कुलं वा स्वीकृत्य भवद्भ्यः शतकोटि रूप्यकाणि वयं दद्मः इति सर्वकारः दास्यति इति वदन्ति। ते मम पक्षे भवन्ति। अन्यन् स्वीकृत्य भवद्भ्यः एवं दास्यामि, ते अपि ते मिथः कलहं कुर्वन्ति। तेषां तेभ्यः प्रभूतं धनं दत्तम्, अस्माकम् अल्पमेव दत्तमिति ते मिथः कलहं कुर्वन्ति। एवं कलहं जनयित्वा, जनानां मिथः कलहं जनयित्वा ते सर्वकारे स्थातुं धनं भोक्तुं वा इच्छन्ति। एवम् अस्माकं राजकीयजनानां कुलगणनं, कुलानां विभजनम् इति अत्यन्तं मुख्यः विषयः। परन्तु कुलम् इति शब्दः अस्माकं सिद्धान्ते वर्तते वा इत्युक्ते, सिद्धान्ते कुत्रापि न वर्तते। केवलं वर्णस्य प्रसक्तिः वर्तते, कुलस्य प्रसक्तिः नास्ति इति वयं सर्वत्र अस्माभिः प्रथमं ज्ञातव्यम्। कुलम् इत्युक्ते वृत्तेः अनुसारेण, उदाहरणतया इदानीन्तनकाले, इदानीं यदा अस्माकं वस्त्राणाम् अपेक्षा अस्ति, 10,000 वत्सरेभ्यः प्राक् अपि वस्त्राणाम् अपेक्षा आसीत्। कश्चन यथा वस्त्रकारः कश्चित् वर्तते, तदानीमपि वस्त्रकारः आसीत्। किमपि उत्तमानि वस्त्राणि इदानीं सन्ति, परन्तु तस्मिन् काले उत्तमानि न आसन् वा न वा इति वयं न जानीमः, परन्तु वस्त्राणि आसन्। एवमेव इदानीं स्वर्णकारः वर्तते, तदानीन्तनकाले अपि उत्तमाः स्वर्णकाराः आसन्। इदानीं लोहकारः इदानीं वर्तते, तस्मिन् समयेपि उत्तमाः, अत्यन्तम् उत्तमाः लोहकाराः आसन्। ते सर्वे अपि तेषां तेषां वृत्तिम् अनुसृत्य ते कुलरूपेण ते एकत्र आगताः। उदाहरणतया तन्तु चर्मकारः एकं कुलं। कस्मात् कारणात् इत्युक्ते, तत्र वृत्तिः वर्तते खलु। तत्र काचित् नैपुण्यं, कश्चित् किमपि नैपुण्यं वर्तते। तत् नैपुण्यं पुत्राय बोधयति, सः स्वपुत्राय बोधयति। एवं पितुः सकाशात् पुत्रः, तस्य सकाशात् तस्य पुत्रः इत्येवं कुले तत् नैपुण्यं वर्तते। अथवा पाटर् इत्युक्ते कुम्भकारः इति चिन्तयन्तु, तत्रापि किञ्चित् नैपुण्यं वर्तते। कार्पेण्टर्, तक्षकः इति चिन्तयन्तु, तत्रापि किञ्चित् नैपुण्यं वर्तते। तक्षकः न तक्षः इति वा तत्रापि नैपुण्यं वर्तते। स्वर्णकारः, तत्रापि नैपुण्यं वर्तते। वस्त्रकारः, नैपुण्यं वर्तते। तदनुसारेण एव तत् कुलम् एवं प्रवृद्धम्। यदा पुत्र्याः विवाहं करोति,
तत्र यस्मिन् तत्र नैपुण्यं वर्तते तस्मै एव पुत्रीं ददाति। एवं कुलानां वर्धनम् एवं जातं, कुलानाम् उत्पत्तिः समाजे एवं जातं। मनुना कुलानि न निर्दिष्टानि, श्रीकृष्णेन कुलानि न निर्दिष्टानि। श्रीकृष्णः कुत्रापि त्वं किं नापितः भव, नापितः इत्युक्ते बार्बर्, अथवा त्वम् अन्यः वस्त्रकारः भव, त्वं किं चर्मकारः भव, त्वं कर्मकारः भव, लोहकारः भव इति श्रीकृष्णेन न निर्दिष्टं, मनुना न निर्दिष्टं, न केनचित् ऋषिणा निर्दिष्टं। कुलमिति समाजस्य व्यवस्था, समाजे समाजस्य किं तेषां तेषां अपेक्षा, किम् अपेक्षा, समाजस्य अपेक्षा वर्तते। अपेक्षा इत्युक्ते तेषां डिसैर्स् वर्तन्ते, न केवलं डिसैर्स्, नेसेसिटीस् इति, आवश्यकता इति। अस्माकं वस्त्राणाम् आवश्यकता वर्तते, लोहस्य आवश्यकता वर्तते, स्वर्णस्य आवश्यकता वर्तते, तच्च कार्पेण्टर् वस्तूनाम् आवश्यकता, चेर् इत्यादीनाम् आवश्यकता वर्तते। अस्माकं आवश्यकतायाः अनुसारेण एव कुलानि उत्पन्नानि, कुलानि जातानि, कुलानि वर्धितानि। एवं समाजस्य परिणामः एव, समाजे परिणामः एव कुलं। परन्तु सिद्धान्ते नास्ति, सिद्धान्ते नास्ति। कश्चित् सिद्धान्ते केवलं चतुर्णां वर्णानां विवरणमेव वर्तते, न तु अत्र कुलानां विवरणं। तत् वयं स्पष्टरूपेण वक्तुं शक्नुमः। कुलं सनातनधर्मः इत्युक्ते कुलम् इति कश्चन राजकीय प्रमुखः उक्तवान्। कर्णाटकदेशेन तमिळदेशे कश्चन महान् नेता, सः उक्तवान्, सनातनधर्मः इत्युक्ते केवलं कुलम् इति। सनातनधर्मे इति, सनातनधर्मे अस्माकं सिद्धान्ते नास्ति। अस्माकं सिद्धान्ते कुत्रापि कुलमिति नास्ति। सिद्धान्ते केवलं वर्णः इति वर्तते। वर्णः तत्रापि गुणानाम् अनुसारेण, एकस्मिन् मनुष्ये अयं गुणः वर्तते, अन्यस्मिन् अन्यः गुणः वर्तते इति गुणानाम् अनुसारेण वर्णः तत्र निरूपितः। परन्तु कुलं न निरूपितम्। ओ त्वं चपरासी भव, त्वं वाशर्मैन् भव, त्वं फिशर्मैन् भव इति न केनापि उक्तम्। एतत् अस्माभिः ज्ञातव्यम्, अस्माभिः वक्तव्यमपि, सर्वदा वक्तव्यं, लेखितव्यं। यदि कश्चित् लेखकः वर्तते चेत् लेखनीयं, सर्वेभ्यः वक्तव्यमपि। कुलमिति ब्राह्मणैः न निर्मितं। कुलम् इति ब्राह्मणैः न निर्मितं, न केनचित् ऋषिणा निर्मितं, न मनुना निर्मितं, न श्रीकृष्णेन निर्मितम् इति स्पष्टरूपेण अस्माभिः वक्तव्यमस्ति। एतावत्पर्यन्तम् अत्र समयः अपि जातः इति मन्ये। एकः एव श्लोकः अत्र पठितः, परन्तु अयं मुख्यः श्लोकः। तत्र मुख्या व्याख्या अपि तत्र वर्तते। मुख्यतया नीलकण्ठचतुर्धरस्य व्याख्या अस्माभिः अवश्यं पठनीया वर्तते। तत्र अन्ये विषयाः तत्र तस्यां व्याख्यायां वर्तन्ते। तपो सत्यं ज्ञानं क्षमा शीलम् आनुशंस्यं तपो घृणा दृश्यन्ते यत्र नागेन्द्र स ब्राह्मण इति स्मृतः। अस्माभिः अत्र नहुषोपाख्यानमपि पठनीयं। यदि सम्यक् ज्ञातव्यं चेत् नहुषोपाख्यानं पठनीयम्। एवमेव धर्मव्याधोपाख्यानमिति अन्यः व्याख्या अन्यत् उपाख्यानं वर्तते। तत् उपाख्यानमपि अस्माभिः श्रीमद्भारते वर्तते, तदपि अस्माभिः अध्येतव्यम्। अत्र समयः अपि जातः। एकः एव श्लोकः अद्य पठितः, तत् अलमिति मन्ये। कश्चित् प्रश्नः वर्तते वा? धन्यवादाः आचार्य। प्रश्नः नास्ति आचार्य। तर्हि समापयामः। हरिः ओम् तत्सत्।